नमस्सभाभ्यः सभापतिभ्यश्च अस्यां सभायां समुपस्थिता विद्वद्वरेण्याः विविधविद्यालयेभ्यः समवेता विदुष्यो विद्वांसश्च राजहंसस्वरूपा निर्णायकाः मम प्रतिस्पर्धिन्यः सख्यः प्रतिस्पर्धिनः सखायश्च अहम् आचलबसेल काष्ठमण्डपस्थे वाग्गुरुकुले अधीयाना छात्रा अस्मि। अहमद्य अत्र जयतु संस्कृतम् इति संस्थया समायोजितेऽस्मिन् कार्यक्रमे सुसाङ्ख्ये कृत्रिममेधायां च संस्कृतभाषा इति शीर्षके स्वकीयं वक्तव्यं प्रस्तौमि। मान्याः, आपाततो विचारणे तु शीर्षकमिदम् असङ्गतमेव प्रतीयते। कुत्र च आधुनिकी कृत्रिममेधा, कुत्र च प्राचीना संस्कृतभाषा, कुत्र च पाणिनेः शब्दतन्त्रं, कुत्र च आधुनिकं सुसाङ्ख्ययन्त्रं। तथापि प्रतिभाषणं संस्कृतविद्वांसो संस्कृतस्य माहात्म्यं गायं नैव क्लामन्ति यत् संस्कृतमेव सुसाङ्ख्यं चालयति, कृत्रिममेधाञ्च परिष्करोति इति। किं वा तर्पणे प्रयुज्यमानं संस्कृतं टङ्कणे उपयोगी वर्तते, किं मेधाकरणे प्रयुज्यमानं संस्कृतं कृत्रिममेधायामपि सहकारी वर्तते। सर्वमेतत् संस्कृतस्य अकारणमहिमामण्डनम् अथवा वास्तविकम्। आगच्छन्तु विदुषां पुरतः काञ्चित् चर्चां कुर्मः। सभाध्यक्षाः वर्तमानानां सर्वासां भाषाणां जननी सहस्रश वैज्ञानिक दार्शनिक ग्रन्थानां च सरणे परम्परा प्राप्त पौरस्त्य संप्रदायानां संवाहिनी भगीरथ रथगातावच्छिन्ना गंगा इव त्रिपथगा वैदिकानां पर्णकुटीरात् वैज्ञानिकानां प्रयोगशाला पर्यन्तं ध्वन्यमाना भाषा एव संस्कृत भाषा वर्तते। इयं भाषा पाणिनि मुनिप्रणीतेन प्रौढव्याकरणबन्धनेन कालत्रयेऽपि न विपरिणमते। सभाध्यक्षाः किं बहुना नास्तं गच्छति युगान्तकालेऽपि संस्कृतसूर्य। सुसाङ्ख्य संस्कृतयोः सम्बन्धः कः इत्यत्र चर्चां कुर्मः। सुसाङ्ख्य संस्कृतयोः सम्बन्धस्य चर्चायाः आरम्भः अमेरिका देशीय वैज्ञानिकेन रिक् ब्रिक्स् महोदयेन 85 एकोनविंशतितमे ईसवीये प्रकाशितात् शोधपत्रादारब्धा, यत्र संस्कृतभाषा सर्वप्रकारेण सुसाङ्ख्यस्य अन्तःस्वरूपस्य भाषायै उपयुक्ता इति अनुमिता। पाणिनि परिष्कृतायां च भाषायां पदक्रमभङ्गे सत्यपि अर्थक्रमभङ्गो न जायते। यथा वक्तारः प्रतियोगितायां वाग्युद्धं प्रकुर्वते, वाग्युद्धं वक्तारः प्रकुर्वते प्रतियोगितायाम्। एतादृशश्चमत्कारः केवलं स्वरभारत्यामेव सम्भवति। मान्याः, संस्कृतस्य अयमेव गुणः सर्वानपि आधुनिक वैज्ञानिक समुदायान् सम्मोहयति। पाश्चात्य भाषाशास्त्रेण ब्लूमफील्ड, नोम चोम्स्की इत्यादयो वैज्ञानिकं मन्याः पाणिनेः भाषाविज्ञानस्य अनुवादं कृत्वा एव प्रसिद्धा सञ्जाता। मान्याः, विश्वस्य सर्वासु भाषासु स्पष्टा तार्किका सूत्रात्मिका उत्पादनशीला भाषा संस्कृत भाषा एव वर्तते, या सुसाङ्ख्यस्य कृते सर्वोपयोगिनी वर्तते। यथा सुसाङ्ख्य एल्गोरिदम् इत्यनेन कार्यं क्रियते, तथैव संस्कृत भाषायामपि पाणिनि प्रणीतेन सूत्राणाम् एल्गोरिदम् इत्यनेन कार्यं क्रियते। संस्कृत भाषायां यदुच्चार्यते तदेव लिख्यते, यल्लिख्यते तदेव उच्चार्यते। एतादृशी व्यवस्था अन्यासु भाषासु नास्ति, या सुसाङ्ख्य संचालने सर्वोपयोगिनी वर्तते। ध्वन्यात्मकी इयं संस्कृत भाषा संश्लेषेण विश्लेषेण च वक्तुं शक्यते। यथा निर्झर झर्झर ध्वनि ध्वनित दिगंतर फलपटलास्वाद चपिलित चंचुपतंग कूलाक्रमणादिक विनीत शाखा शाखी समूह व्याप्त सुंदर पर्वत खंड आसीत्। पुरश्च कः खगौघांग चिच्छौजा झय्यो टौठी डडन्हणः तथो दधीन् पफर्बाभि मयूरिल्वाशिशांसः। महोदयाः, इदं कादिहान्त व्यञ्जन वर्ण घटितं सार्थकं काव्यमयं पद्यं वर्तते। अधुना संसारे व्यक्तेः, परिवारस्य, समाजस्य, समग्रस्य देशस्य वा सर्वमपि महत्त्वपूर्णं सामान्यं वा निर्णयं कृत्रिममेधा एव करोति। कृत्रिमबौद्धिकता आधुनिक विज्ञानस्य सा शाखा वर्तते, या मानवमस्तिष्कस्य इव तर्कस्य, विचारस्य, निर्णयस्य वा क्षमतां प्रविधिमाध्यमेन साधयति। अस्याश्च मशीन् लर्निङ्ग्, डीप् लर्निङ्ग्, LLM, नेचुरल् लैङ्ग्वेज् प्रोसेसिङ्ग् इत्याद्यः शाखाः सन्ति। प्रविधेः प्रशिक्षणं भाषया एव भवति। भाषा यदि स्पष्टा तार्किका त्रुटिशून्या भवति तर्हि प्रशिक्षणं प्रतिफलं च त्रुटिरहितमेव भवति। कृत्रिमबौद्धिकतायाः विकासे संस्कृतभाषा एव सर्वोपयोगिनी वर्तते इति वैज्ञानिकानामपि सम्मतिः। यदि च संस्कृतस्य सम्बन्धः सुसाङ्ख्ये कृत्रिममेधायां वा भवति तर्हि संस्कृतस्य विकासाय, प्रसाराय, संस्कृतवाङ्मये निहितज्ञानस्य प्रकाशाय च महान् सहयोगः भवति। कृत्रिमबौद्धिकताधारिता ऑप्टिकल कैरेक्टर रेकग्निशन, चैट बॉक्स, डिजिटल डिक्शनरी, संस्कृतवाणी सहायक, संस्कृतस्य साहित्यस्य प्रविधीकरणं, वैदिक AI इत्याद्याः परियोजनाः विकास्य संस्कृतस्य प्रचारं कर्तुं शक्नुमः। अतः सुसाङ्ख्यस्य स्तरोन्नत्यै कृत्रिममेधायाः
त्रुटिराहित्याय यथा संस्कृतस्य परमोपयोगित्वं वर्तते तथैव संस्कृतस्य प्रचाराय विकासाय च सुसाङ्ख्यस्य कृत्रिममेधायाश्च परमोपयोगित्वं वर्तते। अतः प्रविधौ वैदिकसन्निधेरावश्यकता वर्तते वैदिकविधौ च प्रविधिसन्निधेरावश्यकता वर्तते इत्युक्त्वा स्वकीयां वाणीं मान्येभ्यः समर्पयामि। जयतु संस्कृतम्।